ఓం శ్రీ గురుభ్యో నమః. శ్రీమహాగణాధిపతయే నమః. హరి ఓం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమస్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः सीदसादनं. श्रीगुरुभ्यो नमः. श्रीमहागणाधिपतये नमः. हरि ओम्. ओं नमो भगवते रुद्राय. ओं नमस्ते रुद्रमन्यवभूतोत इषवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. जातयिषुशिवतमा शिवं बभूवते धनुः शिवा शरव्याया तवतया नो रुद्रमृडया. याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकसीः यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुरु माहिकुंसीः पुरुषं जगतु शिवेनुवतसा त्वा गिरिजाच्छा वदामसि यदा नः सर्वमिज्जगत यष्मगुं सुमना सदध्यवोतिर्धिवक्ता प्रथमो दैव्यो विशकुहीगुश्च सर्वा अन्त्यम्भयं सर्वाश्च यातु धान्यः असौ यस्ताम्रो अर्णवतबभ्रुषु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैशाखुं हेडजीमहे असव्योऽवसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुतः आर्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीजुषे अथो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः प्रमुञ्च धन्वनस्तमभजो रात्रियोद्यां याश्च ते हस्त इषवः पराता भगवो वपा अपतत्य धनुस्त्वकं सहस्राक्ष शतेषु तेन शीर्यशल्यानां मुखा शिवो नश्वमना भवाभिज्यं धनुः कवर्दिनो विशल्यो बाणवागम् उता अने सन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदस्त्वमयक्ष्मजा परिभुजा नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्य मुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषदिस्तवारे अश्वन्निधेहितं नमस्ते अस्तु भगवनु विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय नमः. नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय विशीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः श्रोता याहं त्याजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्वनां पतये नमः नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण विशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रुकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो शिमद्भ्यो नक्तञ्जरद्भ्यः प्रकृन्तानां पतये नमो नमो उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः शवाभ्यः शवापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम व्याधिनीभ्यो विविध्यन्ति
गणपतिभ्यश्च वो नमो नमो गणाभ्यस्पृगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्य सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः तङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगजुभ्यश्वरिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कवर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च पिविष्टाय च नमो मीढुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो ग्रियाय च प्रथमाय च नमः आशवे च अजिराय च नमः शीघ्रियाय च श्रीव्याय च नमः ऊर्म्याय च वश्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च चापरजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः शोभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय च आसुरधाय च नमः शूराय च अपभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णवे च प्रमुरुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेषवे चायुधने च नमः स्वायुधाय च स्वधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः शूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो वेग्याय च विद्युत्याय च नमः दीर्घ्रियाय चातप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च भजो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च लाद्याय च नमः शिष्याय च फेन्याय च नमः शिगत्याय च प्रवाह्याय च नमः ईरिण्याय च प्रपथ्याय च नमः किकुंसिलाय च शयनाय च नमः कवर्दिने च पुलस्तरे च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शूर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमो पुकुरमाणाय च आभिघ्नते च नमः आख्यरते च प्रख्यरते च नमो वक्रिकेभ्यो देवानागमूर्धजेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नमः आनिरुहतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनाम् आभैर्मारो मो येषां किञ्चन मम तु जाते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी दजानो व्रजेवसे एजमागं रुद्राय तपसे कवर्दिने जयद्वीराय प्रभरामहे मतिं यथा नस्य वशद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतरो वयस्कृतिक्षयद्वीराय नमसा विधेमते इच्छं जजोश्चमनुरायुजे पिता ततश्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानोऽवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषमानो गोषमानो अश्वेषु रीरितः वीरान्मानो रुद्रभामितो वधीरविष्मन्तो नमसा विधेमते आरात्यघोघ्नवतपूरुषघ्ने जयद्वीरायसं नमस्मेते अस्तु रक्षा च नो अधिच देव ब्रूहि यथा जन शर्म गच्छद्विवरोहास्तु हि कृतं कर्तशतं जीवानं मृगन्न भीम मुपहतृमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्योपं
तृषेनाः परिणो रुद्रस्य हेतिर्वृणक्तवरित्वेषस्य दुर्मतिरघायो अवस्थिरामघवद्यस्तनुष्वमेध्वस्तु काज तनिराजमृडयामीजुष्टमदेवतपः शिवो नश्वमना भव परमे वृक्ष आयुधन्निधाज कृत्तिं वतान आचरपिनाकं बिभ्रदागैः विकृतविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्योपं तुताः सहस्राणि सहस्रथा बाहुवोस्तव हेतजहता सामीशानो भगवः पराचीनामुखाकृतिः सहस्राणि सहस्रसोजे रुद्रादिभूम्यां तेषागुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे बबाधि नीलग्रीवाश्रितिकण्ठा शर्वादः क्षमाचरा नीलग्रीवाश्रितिकण्ठा दिवगूर्द्रा उपस्थिता ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिता ये भूताना मदिपतयो विजगाधक्कवर्दिना ये अन्येषु विविध्यन्ति पात्रेषु भोजनानु ये पदां मदरक्षय ऐलवृताय विजितः एतेऽर्थानि प्रतिरन्ति सृगावन्तो निषङ्गिणः एतावन्तश्च भूजागं षष्ठिशो रुद्रावितस्थिरे तेषागं सहस्रयोजनेव धन्वानि तन्मते नमो रुद्रेभ्यो रे पृथिव्यां येऽन्तरिक्षे दिविजेषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचैर्दश दक्षिणा दश प्रतीचैर्दशोदीचैर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु तेजं विष्मो यश्च नोद्वेष्टितं वोजं भेदधामि त्र्यम्बकं युजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ जो अप्सुयवोषधीशजो रुद्रो विश्वा भवना विवेश तस्मै रुद्राय नमोऽस्तु। ओं शान्तिः शान्तिः शान्तिः।